ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ ಜ್ಯೋತಿಷ್ಯ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿರಿ ಹಂಗೆ ಶೇರ್ ಮಾಡಿರಿ ಲೈಕ್ ಮಾಡಿರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ನೋಟಿಫಿಕೇಷನ್ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪದ ಕ್ಲಿಕ್ ಮಾಡಿರಿ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमा नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाधाया महाविष्णवे नमः ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामयविनाशनाय त्रैलोक्यनाथाय महाविष्णवे नमः या जाता ओषधयो देवेभ्यस्तृयुगम् पुरा मन्दामि बभ्रूणामहगम् शतम् धामानि सप्त च शतम्बोऽम्बधामानि सहस्रमुतबोरुहः अथाशतक्रत्व योजमिमम् मे अगतम् कृता पुष्पावते प्रसोवते स्फलिनीरफला उता अश्वा इव सजित्परेर्वेरुधः पारयिष्णवः ओषधीरिति मातरस्तद्दो देवेरुपब्रुवे पागंसि विघ्नतेरितलपश्चातयमानाः अश्वत्थेवो निषदनम् प्रणेवो वसतिः कृता गोपा जयित्किला सथयत्सनवथपोरुषम् यदहम् वाजयन्निमा ओषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुराजीभगृभो यथा राजा नस्तमिता राजानस्तमिताविव विप्रस्त उच्यतेऽभिजग्रक्षोहामीपचातनः निष्कृतिर्नामव माताथा यो जग्रस्थसङ्कृति सराः पतत्रिणी इष्टनयदामय त्रि निष्कृता अन्यावो अन्यामवत्त्वम्यान्यस्या उपावता ताः सर्वा ओषधयः संविधाना इदम् मे प्रावतावचः उच्छुष्मा ओषधीनाम् गावो गोष्ठादिवेरते धनगम् तनि नामात्मानम् तपपूरुष अतिविश्वाः परिष्ठास्तेन इव व्रजमक्रमुः ओषधजः प्रातित्यभुर्जित्यम् तनुवागम् रपः यास्त आतस्थुरात्मानया आविदुशः परः परुः तास्ते यक्ष्मम् निबाधन्तामुग्रो मध्यमशीदिव साकम् यक्ष्मप्रपतस्येन किना साकम् वा तस्य भ्राज्या साकम् नश्च निहाकजा अश्वापती गुंसौ भवति मोर्जयन्ति मुदोजसम् आविच्छि सर्वा ओषधीरस्मा अरिष्टतातये याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणी एः बृहस्पतिप्रसूतास्ता नो मुञ्चन्त या ओषधजस्तो बराज्ञेः प्रविष्टाः पृथिवी मनो त्वमस्त्युत्तमा प्रणो जीवा तवे सुवा अवपतम् दिव ओषधयः परी यम् जीवमश्नवा महैनसरिश्चातिपूरुषः याश्चेदमुपशण्ण्वन्ति याश्च दूरम् परागताः इह सङ्गद्यता सर्वा अस्मै सम् दत्तभेषजम् मा वौरिषत्खनिता यस्मै चाहम् खनामिवह विपच्चतुष्पदस्माकगम् सर्वमस्तनातुरम् ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगम् राजम् पारयामसि